नाणीकनिकाशपदाकृताभ्यां नानाविमोहादिनिवारिताभ्यां नमज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नृपाणिमौली व्रजरत्नकान्ति सरेद्विराजच्छशकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्क्तेर् नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणबाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वाक्षापराणाम् अखिलेष्टदाभ्याम् स्वाहा सहायाक्षधुरन्धराभ्यां स्वान्ताच भावव्रतपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां श्री सद्गुरु महाराज की जय। यो नित्यमधीयताम् वेदो नित्यमधीयताम् तदुदित
तदुदितं कर्म स्वनुष्ठीयताम् तदुदितं कर्म स्वनुष्ठीयताम् तेनेशस्य विधीयताम् तेनेशस्य विधीयताम् अपचिति काम्ये मतिस्त्यज्यताम् अपचिति काम्ये मतिस्त्यज्यताम् पापौघः परिधूयताम् पापौघः परिधूयताम् भवसुखे दोषोऽनुसन्धीयताम् भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छाव्यवसीयताम् आत्मेच्छाव्यवसीयताम् जगदातूर्णं विनिर्गम्यताम् निजगृहातूर्णं विनिर्गम्यताम् सङ्गत्सत्सु विधीयताम् सङ्गसत्सु विधीयताम् भगवतो भक्तिर्दृढा धीयताम् भगवतो भक्तिर्दृढा धीयताम् शान्त्यादिपरिचीयताम् शान्त्यादिः परिचीयताम् दृढतरं कर्माशु सन्त्यज्यताम् दृढतरं कर्माशु सन्त्यज्यताम् सद्विद्वानुपसर्प्यताम् सद्विद्वानुपसर्प्यताम् प्रतिदिनं तत्पादुका सेव्यताम् प्रतिदिनं तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमध्यताम् ब्रह्मैकाक्षरमध्यताम् श्रुतिशिरो वाक्यं समाकर्ण्यताम् श्रुतिशिरो वाक्यं समाकर्ण्यताम् वाक्यार्थश्च विचार्यताम् वाक्यार्थश्च विचार्यताम् श्रुतिशिरः पक्षः समाश्रीयताम् श्रुतिशिरः पक्षः समाश्रीयताम् दुस्तर्कासु विरम्यताम् दुस्तर्कात् सुविरम्यताम् श्रुतिमतस्तर्कोऽनुसन्धीयताम् श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मास्मीति विभाव्यताम् ब्रह्मास्मीति विभाव्यताम् अहरः गर्वः परित्यज्यताम् अहरः गर्वः परित्यज्यताम् देहोऽहं मतिरुच्यताम् देहोमतिरुच्यताम् भजनेर्वादः परित्यज्यताम् बुधजने पादः परित्यज्यताम् क्षुद्व्याधिश्च चिकित्स्यताम् क्षुद्व्याधिश्च चिकित्सताम् प्रतिदिनं भिक्षौषधं भुज्यताम् प्रतिदिनं भिक्षौषधं भुज्यताम् त्वन्नं न तु याच्यताम् स्वाध्वन्नं न तु याच्यताम् विधिवशात् प्राप्तेन सन्तुष्यताम् विधिवशात् प्राप्तेन सन्तुष्यताम् शीतोष्णादिविषह्यताम् शीतोष्णादिविषह्यताम् न तु वृथा वाक्यं समुच्चार्यताम् न तु वृथा वाक्यं समुच्चार्यताम् उदासीन्यमभीक्ष्यताम् औदासीन्यभीक्ष्यताम् जनकृपानैष्ठुर्यमुत्सृज्यताम् जनकृपानैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमास्यताम् एकान्ते सुखमास्यताम् परतरे चेतः समाधीयताम् परतरे चेतः समाधीयताम् नाल्मासु समीक्ष्यताम् पूर्णात्मासु समीक्ष्यताम् जगदिदं तद्बाधितं दृश्यताम् जगदिदं तद्बाधितं दृश्यताम् प्राक्कर्म प्रविलाप्यताम् प्राक्कर्म प्रविलाप्यताम् चितिबलाज्ञाप्युत्तरैः सृष्यताम् चितिबलान्नाप्युत्तरैः श्लिष्यताम् प्रारब्धं इह भुज्यताम् प्रारब्धं त्विह भुज्यताम् परब्रह्मात्मना स्थीयताम् अथ परब्रह्मात्मना स्थीयताम् भज गोविन्दं भज गोविन्दं गोविन्दं
गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति दुर्गृंश्चरणे मूढजगी धनागमकृष्णां कुरु सद्बुद्धिं मनसि वितृष्णाम् यल्लभसे निजकर्मोपात्तं वित्तं तेन विनोदय चित्तम् नारीस्तनभरणाभिदेशं दृष्ट्वा मामोहावेशम् मां सबसादि विकारं मनसि विचिन्तय वारं वारम् मणिजलगतजलमतितरलं तद्वज्जीवितमतिशयचपलम् व्याध्यभिमानग्रस्तं लोकं शोकहतं च समस्तं यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक्तः पश्चाज्जीवति जर्जरदेहे वार्तां कोऽपि न पृच्छति गेहे यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायो देहापाये भार्या बिभ्यति तस्मिन् काये बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परमे ब्रह्मणि कोऽपि न लग्नः काले कान्तकस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं कुतः आयातः तत्त्वं चिन्तय तदिह भ्राता सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्तिः जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरा जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरा या संविदुज्जृम्भते या संविदुज्जृम्भते या ब्रह्मादिपिपीलिकान्ततनुषु या ब्रह्मादिपिपीलिकान्ततनुषु प्रोता जगत्साक्षिणी प्रोता जगत्साक्षिणी सैवाहं न जगृह्य
दृश्यवस्तुतिः सैवाहं न च दृश्यवस्त्वति दृढप्रज्ञापि यस्यास्ति चेत् दृढप्रज्ञापि यस्वास्ति चेत् चण्डालोऽस्तु सदुद्विजोऽस्तु चण्डालोऽस्तु सद्विजोऽस्तु विद्येषा मनीषा मम गुरुरित्येषा मनीषा मम ब्रह्मैवाहमिदं जगच्च सकलम् ब्रह्मैवाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् चिन्मात्रविस्तारितं सर्वं चैतदविद्यया प्रकृतया शेषं मया कल्पितम् सर्वं चैतदविद्यया प्रकृतया शेषं मया कल्पितम् इत्थं यस्य दृढामतिः सुखतरे इत्थं यस्य दृढामतिः सुखतरे नित्ये परे निर्मले नित्ये परे निर्मले चण्डालोऽस्तु सदुद्विजोऽस्तु चण्डालोऽस्तु सदुद्विजोऽस्तु गुरुरित्येषा मनीषा मम गुरुरित्येषा मनीषा मम शश्वन्नश्वरमेव विश्वमखिलम् शश्वन्नश्वरमेव विश्वमखिलं निश्चित्य वाचा गुरोः निश्चित्य वाचा गुरो नित्यं ब्रह्म निरन्तरं विमर्शता नित्यं ब्रह्म निरन्तरं विमृशता राजशान्तात्मना निर्व्याजशान्तात्मना भूतं भावि च दुष्कृतं प्रदहता भूतं भावि च दुष्कृतं प्रदहता संविन्मये पावके संविन्मये पावके प्रारब्धाय समर्पितं स्ववपुरित्येषा मनीषा मम प्रारब्धाय समर्पितं स्ववपुरित्येषा मनीषा मम या तिर्यन्नरदेवताभिरहमित्यन्तस्फुटा गृह्यते याभिर्यन्नरदेवताभिरहमित्यन्तस्फुटा गृह्यते यद्भासा हृदयाक्षरेह विषया यद्भासा हृदयाक्षदेन विषया स्वतो चेतना भान्ति स्वतो चेतना तां भास्ये विहितार्कमण्डलनिभाम् तां भास्ये विहितार्कमण्डलनिभा स्फूर्तिं सदा भावयन् स्फूर्तिं सदा भावयन् येनर्वृतमानसो योगी निर्वृतमानसो योगीनर्वृतमानसो हि गुरुरित्येषा मनीषा मम योगी निर्वृतमानसो हि गुरुरित्येषा मनीषा मम यत्सौख्याम्बुधिलेशलेशत इमे यत्सौख्याम्बुधिलेशलेशत इमे शक्रादयो निर्वृता शक्रादयो निर्वृता चित्ते नितरां प्रशान्तकलने यच्चित्ते नितरां प्रशान्तकलने लब्ध्वा मुनिर्निर्वृता लब्ध्वा मुनिर्निर्वृता यस्मिन्नित्यसुखाम्बुधौ गलितधी यस्मिन् नित्यसुखाम्बुधौ गलितधी ब्रह्मैव न ब्रह्मवित् ब्रह्मैव न ब्रह्मविद् कश्चित् ससुरेन्द्रवन्दिवपदो मनीषा मम यः कश्चित् ससुरेन्द्रवन्दितपदो नूनं मनीषा मम मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानाम् मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानां शान्तेव सदृशगणैरावृतम्
ब्रह्मनिष्ठैः स्वशिष्ठान्तेव सदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषण्णम् वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् सकलमुनिजनानां ज्ञानमाधारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जनमरणबुद्धचेतलक्षं नमामि जननमरणदुःखच्छेददक्षं नमामि चित्रं वटतरोर्मूले चित्रं पडतरोर्मूले वृद्धा शिष्या गुरुर्युवा वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानम् गुरोस्तु मौनं व्याख्यानम् शिष्यास्तु छिन्नसंशयाः शिष्यास्तु छिन्नसंशयाः निधये सर्वविद्यानां निधये सर्वविद्यानां षजे भवरोगिणां भिषजे भवरोगिणां गुरवे सर्वलोकानां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः दक्षिणामूर्तये नमः ॐ नमः प्रणवार्थाय ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये शुद्धज्ञानैकमूर्तये मलाय प्रशान्ताय निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः दक्षिणामूर्तये नमः विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि माययाद्भूतं यथा निद्रया पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं तां निर्विकल्पं पुनः बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलनामैचित्र्यचित्रीकृतम् मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया मायावीव विजृम्भयत्वपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिभौ यः साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिभौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये
श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्दमनुभात्येतत् समस्तं जगत् जानामीति तमेव भान्तमनुभाते तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये एकं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालां भजटोपमास्ताभिः याङ्गाभृशं वादिनः श्रीबालाङ्घजडोपमास्त्वहमिति भ्रान्ताभृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये राहुग्रस्तविभागरेन्दुसदृशो मायासमच्छादना राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादना सुषुप्तपुमान् सन्मात्रकरणोपसंहरणतो योगोत्सुषुप्तः पुमान् प्रातस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वभिः बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः सदा व्यावृत्वा स्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रात्मना भेदत शिष्याचार्यतया तथैव पितृपुत्रात्मना भेदः स्वप्ने जागृति वाक्य एष पुरुषो माया परिभ्रामितः स्वप्ने जागृतिवाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये दूरं धास्य नरो निजोऽम्बरमहर्नाथो हिमांशुः पुमान् घोरं भास्य नरो निलोम्भरमहर्नाथो हिमांशुः पुमान् याभादिचराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् इत्याभादिचराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभुः नान्यत्किञ्चन विद्यते विमृशतां
प्रकाशतां यस्मात् परस्माद् विभो तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादस्मिंस्तवे सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादस्मिंस्तवे नास्य श्रवणात् संकीर्तनात् तेनास्य श्रवणात् तदर्थमननाध्यानात् च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्धेत पुनरस्तथा परिणतं चैश्वर्यमव्याहतम् सिद्धेर्तत्पुरनष्टधा परिणतं चैश्वर्यमव्याहतम् प्रकाशात्मिकया शक्त्या प्रकाशात्मिकया शक्त्या प्रकाशानां प्रभाकरः प्रकाशानां प्रभाकरः प्रकाशयति यो विश्वम् प्रकाशयति यो विश्वम् प्रकाशोऽयं प्रकाश्यताम् ഒരുമിച്ച് ചെല്ലാനറിയോ മനോഹംകാരചിത്താനിനാഹം ന ച ശ്രോത്രജിഹ്വേ ന ച ഘ്രാണനേത്രേ ന ച വ്യോമഭൂമിർന തേജോ ന വായുഃ ചിദാനന്ദരൂപഃ ശിവോऽഹം ശിവോऽഹം चिदानन्दरूपः शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायुः न वा सप्तधातु न वा पञ्चकोशः न वा पाणिपादौ न चोपस्थपायुः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं ज्ञानानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञा अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं न मृत्यो न शङ्का न मे जातिभेदः पिता नैव मे नैव माता च जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभुत्वा च सर्वत्र सर्वेन्द्रियाणां न चासङ्गतो नैव मुक्तिर्न बन्धः चिदानन्दरूपः शिव
शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहम्